श्रवाय च प्रतिश्रवाय च अतिशयनाय च सुरताय च सूराय च वधिन्दते च विने च वरोधिने च बिल्बिने च कवचिने च काय च सुरसेनाय च दुग्धभ्याय च अभियाय च कृते च परुषाय च दूताय च प्रहिताय च विने च शुभमते च अस्ति श्रेषवे च युधने च स्वायुधाय च सुधन्वने च श्रुत्याय च पथ्याय च आद्याय च वीर्याय च सूत्याय च सरस्याय च आद्याय च वेशन्ताय च भूप्याय च वट्याय च वस्याय च वस्याय च मेघ्याय च विद्युत्याय च त्रियाय च नव्याय च वाद्याय च रेश्म्याय च वासुर्याय च वासुवाय हर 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 नमः सोमाय च रुद्राय च ताम्राय च अक्षाय च नमः शङ्गाय च पशुपतये च राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च तेजहनीये च नमो वृक्षेभ्यो हरिकेशेभ्यः काराय नमः शम्भवे च मयोभवे च कराय च वयस्कराय च नमः शिवाय च शिवतराय च कीर्त्याय च पूर्याय च नमः भाग्याय च वाद्याय च धर्माय च उत्तराय च नमः आतार्याय च राज्याय च कृष्णाय च भेद्याय च नमः सिकत्याय च प्रवाह्याय च